ಓಂ ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ. ಹರಿಃ ಓಂ. ಶುಕ್ಲಾಂಬರಧರೌ ವಿಷ್ಣುಂ ಶಶಿವರ್ಣಂ ಚತುರ್ಭುಜಂ ಪ್ರಸನ್ನವದನಂ ಧ್ಯಾಯೇತ್ ಸರ್ವವಿಘ್ನೋಪಶಾಂತಯೇ. ಗುರುರ್ಬ್ರಹ್ಮಾ ಗುರುರ್ವಿಷ್ಣುಃ ಗುರುದೇವೋ ಮಹೇಶ್ವರಃ. ಗುರುಃ ಸಾಕ್ಷಾತ್ ಪರಬ್ರಹ್ಮ ತಸ್ಮೈ ಶ್ರೀ ಗುರವೇ ನಮಃ. सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा. पीताम्बरं करविराजितशङ्खचक्रकौमोदगी सरसिजं करुणा समुद्रं राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं प्रतिभावयामि. ओम नमो भगवते वासुदेवाय. ओम श्री कृष्णाय परब्रह्मणे नमः. अथ श्रीमन्नारायणीयं प्रथमं दशकं श्रीभगवद्महिमानुवर्णनं सान्द्रानन्दावबोधात्मकमनुपमिदं कालदेशावधिभ्यां निर्मुक्तं नित्यमुक्तं निगमशतसहस्रेण निर्भास्यमानम् अस्पष्टं दृष्टमात्रे पुनरुरुपुरुषार्थात्मकं ब्रह्मतत्त्वं तत्तावद्भाति साक्षात् गुरुपवनपुरे अन्तभाग्यं जनानाम्. एवं दुर्लभ्य वस्तुन्यपि सुलभतया हस्तलब्धे यदन्यत् तन्वा वाचाध्या वा भजति पदजनक शुद्रतैव स्फुटेयम्. ये ते तावत् पयन्तु स्थिरतरमनसा विश्वपीडापहत्यै निःशेषात्मानमेनं गुरुपवनपुराधीशमेवाश्रयामः. सत्त्वं यत्तत्पराभ्यामपरिकलनतो निर्मलन्तेन तावत् भूतैर्भूतेन्द्रियैस्ते वपुरिति बहुशः श्रूयते व्यासवाक्यम्. तच्चत्वाद्ययत्तच्छादितपरसुखचित् गर्भनिर्भासरूपं तस्मिन् धन्या रमन्ते श्रुतिमतिमधुरे सुग्रहे विग्रहे ते. निष्कम्बे नित्यपूर्णे निरवधि परमानन्दपीयूषरूपे निर्लीनानेकमुक्तावलिसुभकदमे निर्मलब्रह्मसिन्धौ कल्लोलोलासतुल्यं खलु विमलतरं सत्त्वमागुस्तदात्मा. कस्मानो निष्कलस्त्वं सकल इति वचस्त्वत्कलास्वेव भूमन्. निर्व्यापारोऽपि निष्कारणमजभजसे यत्क्रियामीक्षणाख्यां तेनैवोदेति लीना प्रकृतिरसति कल्पाभिकल्पादिकाले. तस्या संशुद्धमंशं कमपि तमतिरोधायकं सत्त्वरूपं सत्त्वं धृत्वा दधासि स्वमहिम विभवा कुण्ठवैकुण्ठरूपम्. तत्ते प्रत्यग्रधाराधरललितकला यावली केलिकारं लावण्यस्यैकसारं सुकृतिजनदृशां पूर्णपुण्यावतारम्. लक्ष्मी निःशङ्कलीला निलयनममृतस्यन्तसन्तोकमन्तः सञ्जत्सञ्चिन्तकानां वपुरनुकलये मारुताकारनाथ. कष्टाते सृष्टिचेष्टा बहुतर भवखेदावका जीव भाजा इत्येवं पूर्वमालोचितमचितमया नैव मत्याभिजाने. नो चेज्जीवाः कथं वा मधुरतरमिदं त्वत्वपुश्चित्रसाद्रं नेत्रैः श्रोत्रैश्च पीत्वा परमरससुधाम्भोधिपूरे रमेरन्. नम्राणां सन्निधत्ते सततमपि पुरस्तैरनभ्यर्थितानप्यर्थान् कामानजस्रं वितरति परमानन्दसान्द्रां गतिं च. इत्थन्निशेषलभ्यो निरवधिकफलः पारिजातो हरे त्वं क्षुद्रं तं शक्रवाडीतृममभिलषति व्यर्थमर्थिप्रजोऽयम्.
कारुण्यात् काममन्यन्त तति खलु परे स्वात्मदस्त्वौ विशेषात् ऐश्वर्यातीशते ये जगति परजने स्वात्मनोऽपीश्वरस्त्वम् कैयुच्चैरारमन्ति प्रतिपतमधुरे चेतनास्फीतभाक्याः त्वं चात्मा रामये वेत्यतुलगुणगणाधारशौरे नमस्ते ऐश्वर्यं शङ्कराद्रीश्वरविनियमनं विश्वतेजोकराणां तेजस्संहारि वीर्यं विमलमपि यशो निःस्पृहश्चोपगीतम् अङ्गासङ्गा सदा श्रीरखिलवदसि न क्वापि ते सङ्गवार्ता तत्त्वादागारवासिन् मुरहर भगवच्छब्दमुख्याशयोऽसि इति श्रीमन्नारायणीये श्रीभगवन्महिमानुवर्णनं नाम प्रथमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते। अथ द्वितीयं दशकं श्रीभगवद्रूपवर्णनम् सूर्यस्पर्धिकिरीटमूर्ध्वतिलकप्रोत्भासि फालान्तरम् कारुण्याकुलनेत्रमाद्रहसितोलासं सुनासापुटम् कण्डोद्यन्मकराभकुण्डलयुगं कण्ठोज्ज्वलकौस्तुभम् त्वत्रूपौ वनमाल्यहारपटल श्रीवत्सदीप्रं भजे केयूराङ्गदकङ्कणोत्तममहारत्नाङ्गुलीयाङ्कित श्रीमत्बाहुचतुष्ट सङ्गतगदा शङ्खारि पङ्केरुहाम् काञ्चित् काञ्चन काञ्चिलाञ्छितलसत्पीताम्बरालम्बिनीम् आलम्बे विमलां पुजस्तुतिपदां मूर्तिं तवार्तिच्छिदम् यत्रैलोक्यमहीयसोऽपि मकितं सम्मोहनं मोहनात् कान्तं कान्तिनिधानतोऽपि मधुरं माधुर्यधुर्यादपि सौन्दर्योत्तरतोऽपि सुन्दरतरं त्वत्रूपमाश्चर्यतोऽप्याश्चर्यं भुवनेन कस्य कुदुकं पुष्णाति विष्णो विभो तत्तादृङ्मधुरात्मकं तपवधू सम्प्राप्य सम्पन्मयी सा देवी परमोत्सुका चिरतरन्नास्ते स्वभक्तेष्वपि तेनास्यापतकष्टमच्युत विभो त्वत्रूपमानोज्ञकप्रेमस्थैर्यमयाद चापलबलाच्चापल्यवातोदभूत् लक्ष्मीस्तावकरामनीयकहृदैवेयं परेष्वस्थिरेत्यस्मिन्नन्यतपि प्रमाणमधुना वक्ष्यामि लक्ष्मीपते एतद्ध्यानगुणानुकीर्तनरसासक्ता हि भक्ता जनाः तेष्वेषा वसति स्थिरैव दयितप्रस्तावदत्तादरा एवं भूतमनोज्ञतानवसुधा निष्यन्दसन्दोहनम् त्वत्रूपं परचित्रसायनमयं चेतोहरं शृण्वताम् सत्यः प्रेरयते मतिं मदयते रोमाञ्चयत् अङ्गकम् व्यासिञ्चत्यभिषीतपाश्वविसरैरानन्दमुचोद्भवैः एवं भूततया हि भक्त्यभिहितो योगस्य योगद्वयात् कर्मज्ञानमयात् भृशोत्तमतरो योगीश्वरैर्गीयते सौन्दर्यैकरसात्मके त्वयि खलु प्रेम प्रकर्षात्मिका भक्तिर्निश्रममेव विश्वपुरुषैर्लभ्या रमावल्लभ निष्कामन्नियतस्वधर्मचरणै यत्कर्मयोगाभिधम् तद्दूरेत्यफलै यदौपनिषदज्ञानो न ज्ञानोपलभ्यं पुनः तत्त्वौ व्यक्ततया सुदुर्गमतरं चित्तस्य तस्मात् विभो
त्वत्प्रेमात्मकं भक्तिरेव सततं स्वादीयसी श्रेयसी अत्यायासकराणि कर्मपटलान्याचर्य निर्यन्मलाः बोधे भक्तिपथे तवाप्युचितता मायान्ति किं तावता क्लिष्ट्वा तर्कपथे परन्तवपुर्ब्रह्माख्यमन्ये पुनः चित्तात्रत्वमृते विचिन्त्य बहुभिः सिद्ध्यन्ति जन्मान्तरैः त्वद्भक्तिस्तु कथारसामृतझरी निर्मज्जनेन स्वयं सिद्ध्यन्ति विमलप्रबोधपदवी क्लेशतस्तन्वती सत्यसिद्धिकरी जयत्ययि विभो सैवास्तु मे त्वत्पदप्रेम प्रौढिरसाद्रता धृततरं वातालयाधीश्वर इति श्रीमन्नारायणीये श्रीभगवद्रूपवर्णनं नाम द्वितीयं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ तृतीयं दशकं भक्तस्वरूपवर्णनं भक्तिप्रार्थना च पठन्तो नामानि प्रमथभरसिन्धो निपतिताः स्मरन्तो रूपन्ते वरद कथयन्तो गुणकथाः चरन्तो ये भक्ताः त्वयि खलु रमन्ते परममो अगन्धन्यान् मन्ये समधिगत सर्वभिलषितान् कथक्लिष्टं कष्टं तव चरणसेवा रसभरेऽप्यनासक्तं चित्तं भवति पत विष्णो कुरुदयां भवत्पादाम्भोजस्मरणरसिको नाम निवहान् अहं गायं कुहचन विवस्यामि विजने कृपा ते जाता चेत् किमिव न हि लभ्यन्तनुभृताम् मदीयक्लेशौघप्रशमनदशा नाम गियति न के लोकेऽस्मिन्ननिशमयि शोकाभिरहिताः भवद्भक्ता मुक्ता सुखगतिमसक्ता विदधते मुनिप्रौढारूढा जगति खलु गूढात्मकदयः भवत्पादाम्भोजस्मरणविरुजो नारदमुखाः चरन्तीशस्वैरं सततपरिनिर्भातपरचित् सदा दाद्वैतप्रसरपरिमग्नाः किमपरम् भवद्भक्तिस्फीता भवतु मम सैव प्रशमयेत् अशेषक्लेशौघन्न खलु कृति सन्देहकनिका न चेत् व्यासस्योक्तिस्तव च वचनन्नैकमवचः भवेन्मिथ्यारथ्या पुरुषवचनप्रायमखिलम् भवद्भक्तिस्तावत् प्रमुखमधुरा त्वद्गुणरसात् किमप्यारूढा चेत् अखिलपरितापप्रशमनी पुनश्चान्ते स्वान्ते विमलपरिबोधोदयमिळन् महानन्दा त्वयितं दिशति किमत प्रार्थ्यमपरम् विधूय क्लेशान् मे कुरु चरणयुग्मं धृतरसं भवत्क्षेत्रप्राप्तौ करमपि च ते पूजनविधो भवन्मूर्त्या लोके नयनमथते पादतुलसी परिघ्राणं श्रवणमपि ते चारुचरिते प्रभूताधिप्याधिप्रसभचलिते मामककृति तदीयन्तत्रूपं परमसुखचिद्रूपमुदीयात् उदञ्चत्रो माञ्जो कलितबहुहर्षाश्रुनिवहः यथा विस्मर्यासं नृपशम पीडा परिभवान् मरुद्गेहाधीश त्वयि खलु पराञ्चोऽपि सुखिनः भवत्स्नेही सोऽहं सुपगुपरितप्ये च किमितम् अकीर्तिस्ते मा भूत् वरद कदभारं प्रशमयन् भवद्भक्तो तं झटिति कुरु मां कंसदमन
किमुक्तैर्भूयोभिस्तव हि करुणा यावदुदीयात् अहं तावद्देव प्रहितविविधार्थप्रलपितः पुरः क्लुप्ते पादे वरद तव नेष्यामि दिवसान् यथा शक्तिव्यक्तन्नतिनुति निषेवाव्रचयन् इति श्रीमन्नारायणीये भक्तस्वरूपवर्णनं भक्तिप्रार्थना चेति तृतीयं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते, नारायणाखिलगुरो भगवन्नमस्ते। अथ चतुर्थं दशकम् अष्टाङ्गयोगवर्णनं योगसिद्धिवर्णनं च। कल्यता मम कुरुष्व तावतीं कल्यते भवदुपासनैयया स्पष्टमष्टविधयोगचर्यया पुष्टयाशु तव तुष्टिमाप्नुयाम् ब्रह्मचर्यदृढतादिभिर्यमैराप्लवादिनियमैश्च पाविताः कुरुमके दृढममी सुखासनं पङ्कजात्यमपि वा भवत्पराः तारमन्तरनुचिन्त्य सन्ततं प्राणवायुमभियम्य निर्मलाः इन्द्रियाणि विषयादथापहृत्यास्मगे भवतुपासनोन्मुखाः अस्फुटे वपुषि ते प्रयत्नतः धारये मधुषणा मुहुर्मुहुः तेन भक्तिरसमन्दराद्रताम् उद्वहेम भवतङ्घ्रिचिन्तकाः विस्फुटावयवभेदसुन्दरं त्वत्त्वपुःसुचिरशीलनावशात् अश्रमं मनसि चिन्तयामहे ध्यानयोगनिरतास्त्वदाश्रयाः ध्यायतां सकलमूर्तिमीदृशीम् उन्मिषन्मधुरताकृतात्मनां सान्द्रमोदरसरूपमान्तरं ब्रह्मरूपमयि तेव भासते तत्समास्वदनरूपिणीं स्थितिं त्वत्समाधिमयि विश्वनायक आश्रिताः पुनरदः परिच्युतौ आरभेमहि च धारणादिकम् इत्थमभ्यसन निर्भरोल्लसत्त्वत्परात्मसुख पितोत्सवाः मुक्तभक्तकुलमौलिताङ्गदाः सञ्चरेम शुकनारदातिवत् त्वत्समाधिविजये तु यः पुनर्मंशुमोक्षरसिकः क्रमेण वा योगवश्यमनिलं षडाश्रयैरुन्नयत्यजशुषुम्नया शनैः लिङ्गतेकमपि सन्त्यजन्नथः लीयते त्वयि परे निराग्रहः ऊर्ध्वलोककुदिकीतुमूर्धदः साधमेव करणैर्निरीयते अग्निवासरवलक्षपक्षगैरुत्तरायणजुषा च दैवतैः प्रापितो रविपदं भवत्परः मोदवान् ध्रुवपदान्तमीयते आस्थितोऽधमकरालये यथा शेषवक्त्रदहनो स्मनात्यते ईयते भवतु पाश्रयस्तथा वेधसः पदमदः पुरैव वा तत्र वा तव पतेत्थवा वसन् प्राकृतप्रलयवेति मुक्तताम् स्वेच्छया खलु पुरा विमुच्यते संविभित्य जगदण्डमोजसा तस्य चक्षुति पयो महो निलत्यो महत्प्रकृति सप्तकावृतीः तत्तदात्मकतया विशन् सुखी यादिते पदमनावृतौ विभो अच्छिरादिकतिमीदृशिं व्रजन् विच्युतिन्न भजते जगत्पते सच्चिदात्मक भवद्गुणोदयान् उच्चरन्तमनिलेश पाहि माम् इति श्रीमन्नारायणीये अष्टाङ्गयोगवर्णनं योगसिद्धिवर्णनं चेति चतुर्थं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते, नारायणाखिलगुरो भगवन्नमस्ते। अथ पंचमं दशकं विराट पुरुषोत्पत्तिवर्णनं व्यक्ताव्यक्तमिदन्न किञ्चित् प्राक् प्राकृतप्रक्षये मायायां गुणसाम्यरुद्धविकृतौ त्वय्या कदायालयं नो मृत्युश्च तदा मृतश्च समभून्नान्हो न रात्रे स्थितिः
तत्रैकस्त्वमशिष्यतः किल परा नन्दप्रकाशात्मना कालः कर्म गुणाश्च जीवनिव का विश्वं च कार्यविभो चिल्लीलारतिमेयुषि त्वयि तदा निर्लीनता माययुः तेषानैव वदन्त्य सत्त्वमयि भोः शक्त्यात्मना तिष्ठताम् नो चेत् किं गगनप्रसूनसदृशां भूयो भवेत् सम्भवः एवं च त्विपरार्थकालविगता वीक्षांसि सृक्षात्मिका बिभ्राणे त्वयि चक्षुभे त्रिभुवने भावाय माया स्वयं मायातः खलु कालशक्तिरखिला दृष्टं स्वभावोऽपि च प्रादुर्भूय गुणान् विकास्य विदधुस्तस्या सहायक्रियाम् माया सन्निहितो प्रविष्ट वपुषा साक्षीति गीतो भवान् भेदैस्तां प्रतिबिम्बतो विविशिवान् जीवोऽपि नैवापरः कालादिप्रतिबोधिता भवता संजोदिता सस्वयं माया सा खलु बुद्धितत्त्वमसृजत्योऽसौ महानुच्यते तत्रासौ त्रिगुणात्मकोऽपि च महान् सत्त्वप्रधानः स्वयं जीवेऽस्मिन् खलु निर्विकल्पमहमित्युद्बोध निष्पातकः चक्रेऽस्मिन् सविकल्पबोधकमहन् तत्त्वं महान् कल्वसौ सम्पुष्टं त्रिगुणैस्तमोति बहुलं विष्णो भवत्प्रेरणात् सोकञ्च त्रिगुणक्रमा त्रिविधता सामात्य वैकारिकः भूयस्तैजसतामसा विधि भवन् नाट्येन सत्त्वात्मना देवानिन्द्रियमाणिनो कृतदिशा वातार्कपाश्यस्विनः वह्नीन्द्राच्युतमित्रकान् विधिश्रीरुद्र शारीरकान् भूमन्मानसबुद्ध्यहङ्कृतिमिलचित्ताख्यवृत्त्यन्वितम् तच्चान्तःकरणौ विभो तव बलात् सत्त्वांश एवासृजते चातस्थैजसतोतशेन्द्रियगणस्तत्तामसांशात् पुनः तन्मात्रन्नभसो मरुत्पुरपते शप्तो जनित्वद्बलात् शप्ताप्योम तदस्य सर्जित विभो स्पर्शन् ततो मारुतं तस्मात् रूपमतो महोधरस चरसं तोयं च गन्धं महीम् एवं माधव पूर्वकलना ध्यात्याद्य धर्मान्वितं भूतग्राममिमं त्वमेव भगवन् प्राकाशयस्तामसात् एते भूतगणास्तद्धेन्द्रियगणा देवाश्च जाताः पृथक् नोषे कुरु भुवनाण्ड निर्मितिविधो देवैरमीभिस्तथा त्वन्नानाविधसूक्तिभिर्नुतगणस्तत्त्वान्यमून्या विशन् चेष्टाशक्तिमुदीर्य तानि घटयन् हैरण्यमण्डौ व्यधाः अण्डं तत्खलु पूर्वसृष्टसलिले तिष्ठत्सहस्रं समाह निर्भिन्दन्न कृताश्चतुर्दश जगद्रूपौ विराटः वयम् साहस्रैः करपादमूर्धनिवहैः निःशेषजीवात्मकः निर्बाधोऽसि मरुत्पुराधिपसमां त्रायस्व सर्वा मया इति श्रीमन्नारायणीये विराट् पुरुषोत्पत्तिवर्णनं नाम पञ्चमं दशकं समाप्तं नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते अथ षष्ठं दशकं विराट् देहस्य जगतात्मत्ववर्णनम् एवं चतुर्दश जगन्मयताङ्गदस्य
पातालमीश तव पादतलौ वदन्ति पादोत्वदेशमपि देवरसातलन्ते कुल्फत्वयं खलु महातलमद्भुतात्मन् जङ्घे तलातलमधो सुतलं च जानु किञ्चोरुभागयुगलौ वितलातले द्वे शोणीतलं जगनमम्बरमङ्गनाभिः पक्षश्च शक्रनिलयस्तव चक्रपाणे ग्रीवामकस्तव मुखं च जनस्तपस्तु फालं शिरस्तव समस्तमयस्य सत्यम् एवं जगन्मयतनो जगताश्रैतैरप्यन्यैर्निबद्धवपुषे भगवन् नमस्ते त्वत्ब्रह्मरन्ध्रपदमीश्वर विश्वकन्द छन्दांसि केशव घनास्तव केशपाशाः उल्लासि चिल्लियुगलन्द्रुहिणस्य गेहं पक्ष्माणि रात्रिदिवसौ सविता च नेत्रे निशेष विश्वरचना च कटाक्षमोक्षः करुणौ दिशोष्वि युगलं तव नासिके द्वे लोभत्रपे च भगवन्नधरोत्तरोष्ठौ तारागणश्च दशनाशमनश्च दंष्ट्रा मायाविगाससहितं स्वसितं समीरः जिह्वाजलौ वचनमीश शकुन्तपङ्क्तिः सिद्धादयस्वरगणा मुखरन्ध्रमग्निः देवाभुजास्तनयुगं तव धर्मदेवः पृष्ठं त्वधर्म इह देव मनसुधांशुः अव्यक्तमेव हृदयाम्बुजमम्बुजाक्ष कुच्चि समुद्रनिवहा वसनन्तु सन्ध्ये शेभः प्रजापतिरसौ वृषणौ च मित्रः श्रोणिस्थलं मृगगणाः पदयोर्नखास्ते हस्त्युष्ट्रसैन्धवमुखा गमनन्तु कालः विप्रादिवर्णभवनौ वदनाब्जबाहू चारोरुयुग्मचरणं करुणाम्बुधे ते संसारचक्रमयि चक्रधर क्रियास्ते वीर्यं महासुरगणोऽस्ति कुलानि शैलाः नाट्यसरित् समुदयस्तरवश्च रोम जीयातितौ वपुरनिर्वचनीयमीश ईदृग्जगन्मय वपुस्तव कर्म भाजां कर्मावसानसमये स्मरणीयमाहुः तस्यान्तरात्मवपुषे विमलात्मने ते वातालयाधिप नमोऽस्तु निरुन्धिरोगान् इति श्रीमन्नारायणीये विरादेहस्य जगतात्मत्ववर्णनं नाम षष्ठं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते सप्तमं दशकं हिरण्यगर्भोत्पत्तिवर्णनम् एवं देव चतुर्दशात्मकजगद्रूपेण जातः पुनः तस्योत्थं खलु सत्यलोकनिलये जातोऽसि धाता स्वयं यं शंसन्ति हिरण्यगर्भमखिलत्रैलोक्यजीवात्मकं यो भूस्फीतरजो विकारविकसन् नानाशुश्रूषारसः सोऽयं विश्वविसर्गतत्तहृदयः सम्पश्यमानः स्वयं ओधं खल्वनवाप्य विश्वविषयं चिन्ताकुलस्तस्थिवान् तावत् त्वञ्जगतां पते तपतपेत्येवं हि वैहायसी वाणीमेणमशिश्रवश्रुतिसुखां कुर्वंस्तव प्रेरणाम् कोऽसौ मामवदत् कोऽसौ मामवदत् पुमानिति जला पूर्णे जगन्मण्डले तेक्षुत्वीक्ष्य किमप्यणीक्षितवता वाक्यार्थमुत्पश्यता दिव्यो वर्षसहस्रमात्ततपसा तेन त्वमाराधितः
तस्मै दर्शितवानसि स्वनिलयौ वैकुण्ठमेकाद्भुतम् माया यत्र कदापि नो विकुरुते भाते जगद्भ्यो बहिः शोकक्रोधविमोगसात्त्वसमुखा भावास्तु दूरं गताः सान्द्रानन्दझरी च यत्र परमज्योतिः प्रकाशात्मके तत्ते धाम विभावितौ विजयते वैकुण्ठरूपौ विभो यस्मिन्नाम चतुर्भुजा हरिमनिष्यामावता तत्विषः नानाभूषणरत्नदीपितदिशो राजद्विमानालयाः भक्तिप्राप्त तथा विधो न तपता दीव्यन्ति दिव्याजनाः तत्ते धाम निरस्तत् सर्वशमलौ वैकुण्ठ रूपञ्जयेत् नानादिव्यवधूजनैरभिवृता विद्युल्लता तुल्यया विश्वोन्मादनहृद्यकातरलतया विद्योतिता शान्तरा त्वत्पादाम्बुजसौरभैककुकुतुकाल्लक्ष्मी स्वयल्लक्ष्यते यस्मिन् विस्मयनीय दिव्यविभवन् तत्ते पदं देहि मे तत्रैवं प्रतिदर्शिते निचपते रत्नासनाध्यासितं भास्वत्कोटिलसत्किरीटकटकाद्या कल्पति प्राकृति श्रीवत्साङ्कितमात्रकौस्तुभमणि छायारुणङ्कारणं विश्वेशां तव रूपमैक्षितविधिस्तत्ते विभो भातु मे कालाम्भोदकलाय कोमलरुचि चक्रेण चक्रन्दिशा आवृण्वानमुदारं मन्दहसितस्यन्तप्रसन्नाननम् राजत्कम्बुकदारिपङ्कजधर श्रीमद्भुजामण्डलम् षष्ठुस्तुष्टिकरौ वपुस्तव विभो मत्रोगमुत्पासयेत् दृष्ट्वा सम्भृतसम्भ्रमः कमलभूत् त्वत्पादपाथोरुहे हर्षावेशवशौ वतो निपतितः प्रीत्या कृतार्थी भवन् जानास्येव मनीषितं मम विभो ज्ञानं तथा पातय त्वयिता भवत्स्वरूप परमित्याचष्टतं त्वां भजे आताम्रे चरणे विनम्रमधतं हस्तेन हस्ते स्पृशन् बोधस्ते भविता न सर्गविधिभिर्बन्धोऽपि सञ्जायते इत्याभाष्य किरं प्रतोऽस्य नितरान् तच्चित्तगूढस्वयं सृष्टौ तं समुत्तैरयस्य भगवन् नुल्लासयोलाघदाम् इति श्रीमन्नारायणीये हिरण्यगर्भोत्पत्तिवर्णनं वैकुण्ठदर्शनं चेति सप्तमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ अष्टमं दशकं प्रलयवर्णनं जगत्सृष्टिप्रकारवर्णनं च एवं तावत् प्राकृतप्रक्षयान्ते ब्राह्मे कल्पे ख्यातिमे लब्धजन्मा ब्रह्मा भूयस्त्वत्त एवाप्यवेदान् सृष्टिं चक्रे पूर्वकल्पोपमानाम् सोऽयं चतुर्युगसहस्रमितान्यहानि तावन्मिताश्च रजनीर्बहुशो निनाय नित्रात्यसौ त्वयि निलीय समं स्वसृष्टैः नैमित्तिकप्रलयमागुरतोऽस्य रात्रिम् अस्मादृशां पुनरकर्मुखकृत्य तुल्यां सृष्टिं करोत्यनुदिनं स भवत्प्रसादात् प्राग्ब्रह्मकल्पजनुषां च परायुषां तु क्षुप्तप्रबोध न समास्ति तथापि सृष्टिः पञ्चाशसप्तमधुना स्ववयोथरूपम् एकं परार्थमतिवृत्य हि वर्तते सौ
तत्रान्त्यरात्रिजनितान् कथयामि भूमन् पश्चाद्दिनावतरणे च भवद्विलासान् दिनावसानेऽथ सरोजयोनिः सुषुप्तिकामस्त्वयि सन्निलिल्ये जगन्ति च त्वज्जडरं समीयुः तदेतमेकार्णवमांस विश्वम् तवैव शेषे फणिराजिशेषे जलैकशेषे भुवने स्म शेषे आनन्दसान्द्रानुभवस्वरूपः स्वयोगनिद्रा परिमुद्रितात्मा कालाख्यशक्तिं प्रलयावसाने प्रबोधयेत्यादिशताखिलादौ त्वया प्रसुप्तं परिसुप्तशक्तिव्रजेन तत्राखिलजीवधाम्ना चतुर्युगानां च सहस्रमेवं त्वयि प्रसुप्ते पुनरद्वितीये कालाख्यशक्तिः प्रथमप्रबुद्धा प्राबोधयत्वां विश्वनाथ विबुध्य सत्त्वं जलगर्भशायिन् विलोक्य लोकानखिलान् प्रलीनान् तेष्वेव सूक्ष्मात् मदया निजान्तस्थितेषु विश्वेषु तदाथ दृष्टिम् ततस्त्वदीयादयिनाभिरन्ध्रात् उदञ्चितं किञ्चन दिव्यपद्मम् नलीननिःशेषपदार्थमाला संक्षेपरूपं मुकुलायमानम् तदेततम्भोरुककुट्मलन्ते कलेबरातोयपथे प्ररूढम् बहिर्निरीतं परितस्फुरद्भिः स्वधामभिर्ध्वान्तमलन्यकृत्य कृन्तते सम्फुल्लपत्रे नितरा विचित्रे तस्मिन् भवद्वीर्यधृते सरोजे सपत्नजन्मा विधिराविरासीत् स्वयं प्रबुद्धाखिलवेदराशिः अस्मिन् परात्मन्ननुपात्मकल्पे त्वमित्थमुत्थापितं पद्मयोनिः अनन्तभूमा मम रोगराशिं निरुन्धि वातालय वासविष्णो इति श्रीमन्नारायणे प्रलयवर्णनं जगत्सृष्टिप्रकारवर्णनं चेति अष्टमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ नवमं दशकं जगत्सृष्टिवर्णनं स्थितस्य कमलोद्भवस्तव हि नाभिपङ्केरुहे कुदस्विदितमम्बुधा उदितमित्यनालोकयन् तदीक्षणकुतूहलात् प्रतिदिशौ विवृता ननक चतुर्वदनतामगात् विकसतष्टतुष्ट्यम्बुजा महार्णव विघूर्णितं कमलमेव तत्केवलं विलोक्य तदुपाश्रयन् तव तनुन्तनालोकयन् कयेष कमलोदरे मगधि निस्सहायो ह्यहं कुतस्विदितमम्बुजं समजनीदि चिन्तामगात् अमुष्य हि सरोरुहः किमपि कारणं सम्भवेत् इति स्म कृतनिश्चयः स खलु नालरन्ध्राध्वना स्वयोगबलविद्यया समवरुढवा प्रौढोधीः त्वदीयमतिमोहनं न तु कलेबरं दृष्टवान् ततः सकलनालिका विवरमार्गको मार्गयन् प्रयस्य शतवत्सरं किमपि नैव सन्दृष्टवान् निवृत्य कमलोदरे सुखनिषण्ण एकाग्रधीः समाधिबलमादधे भवदनुग्रहैकाग्रही शतेन परिवत्सरै दृढसमाधिबन्धोल्लसत्प्रबोध विशदीकृतस्य खलु पत्मिनी सम्भवः अदृष्टचरमद्भुतं तव हि रूपमन्द्रदृशा व्यचष्ट परितुष्टधीर्भुजगभोगभागाश्रयम् किरीटमकुटोल्लसत्कटकहारकेयूरयुग्मनिस्फुरितमेखलं सुपरिवीतपीताम्बरम् कलाय कुसुमप्रभं कलतलोल्लसत्कौस्तुभं
वपुस्ततयि भावये कमलजन्मने दर्शितम् श्रुतिप्रखर दर्शित प्रचुरै वैभव श्रीपते हरे जय जय प्रभो पदमुपैषितिष्ट्या दृशोः कुरुष्वधियमाशु मे भुवन निर्मितौ कर्मटा इति द्रुहीण वर्णितस्वगुणपं हिमा पाहि माम् लभस्व भुवनत्रयी रचन तक्षतामक्षतां गृहाणमदनुग्रहं कुरु तपश्च भूयो विधे भवत्वखिलसाधनी मयि च भक्तिरत्युत्कटे त्वदीयकिरमा दधा मुदितचेतसौ वेधसम् शतं कृततपास्ततः स खलु दिव्यसंवत्सरान् अवाप्य च तपोबलं मतिफलं च पूर्वाधिकम् उदीक्ष्य किल कम्पितं पयसि पङ्गुजौ वायुना भवत्फलविजृम्भितः पवनपादसी पीतवान् तवैव कृपया पुनः सरसिजेन तेनैव सह प्रकल्प्य भुवनत्रयीं प्रभवृते प्रजानिर्मितौ तथाविध कृपाभरो गुरुमरुत्पुराधीश्वर त्वमाशु परिपाहि मां गुरुतयोक्षितैरीक्षितैः इति श्रीमन्नारायणीये जगत्सृष्टिवर्णनं नाम नवमं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ दशमं दशकं सृष्टिवैविध्यवर्णनं वैकुण्ठवर्धितफलोऽथ भवत्प्रसादात् अम्भोजयो निरुसृजत् किल जीवदेहान् स्थास्तु निभूरुकमयानि तथा तिरश्चां चादिं मनुष्य निवहानपि देवभेदान् मिथ्याग्रहास्मि मदिराकविकोपभीतिः अज्ञानवृत्तिमिति पञ्चविधां सृष्ट्वा उद्दामतामसपदार्थविधानदूनः तेने त्वदीयचरणस्मरणौ विशुद्ध्यै तावत् ससर्ज मनसा सनकं सनन्तं भूयः सनातनमुनिं च सनत्कुमारं ते सृष्टिकर्मणि तु तेन नियुज्यमानाः त्वत्पादभक्तिरसिका जगृह्णवाणीम् तावत् प्रकोपमुदितं प्रतिरुन्धतोऽस्य भ्रूमध्यतो जनी मृतो भवतेकदेशः नामानि मे कुरु पदानि च विरिञ्चेत्यादौ रुरोत किल तेन स रुद्रनामा एकादशाह्वयतया च विभिन्नरूपं रुद्रौ विधाय दयिता वनिता च दत्त्वा तावन्त्यदत्तच्च पदानि भवत्प्रणुन्नः प्राह प्रजा विरचनाय च सादरन्तम् रुद्राभिसृष्टभयताकृतिरुद्रसङ्घसम्पूर्यमाण भुवनत्रयभीतचेताः मामा प्रजा सृजत् तपश्चरमङ्गलाये त्याचष्टतं कमलभूर्भवतीरितात्मा तस्याधसर्गरसिकस्य मरिचिरत्रिः तत्राङ्गिरः क्रतुमुनिः पुलः पुलस्त्यः अङ्गादजायत भृगृष्टवसिष्ठतक्षौ श्रीनारदश्च भगवन् भवदङ्घ्रिदासः धर्मादिकानभिसृजन् नथ कर्तमञ्च वाणिविधाय विधिरङ्गज सङ्कुलोऽभूत् त्वत्पोधितैः सनक तक्षमुखैस्तनूजैः उद्बोधितश्च विररामतमो विमुञ्जन् वेदान् पुराणनिवहानपि सर्वविद्याः कुर्वन् निजाननगना चतुराननोऽसौ पुत्रेषु तेषु विनिधाय ससर्गवृद्धिम् अप्राप्नुवंस्तव पदाम्बुजमाश्रितोऽभूत् जानन्नुपायमधदेकमजो विभज्य स्त्रीपुंसभावमभजन् मनुतत्वधूभ्यां ताभ्यां च मानुषकुलानि विवर्धयं स्वं
गोविन्द मारुत पुरेश निरुन्धिरोगान् इति श्रीमन्नारायणीये सृष्टि वैविध्य वर्णनं नाम दशमं दशकं समाप्तं। नारायणाखिल गुरो भगवन् नमस्ते। नारायणाखिल गुरो भगवन् नमस्ते। अथ एकादशं दशकं सनकादीना वैकुण्ठ प्रवेश वर्णनं जय विजय शाप वर्णनं हिरण्यकशिपु हिरण्याक्षोत्पत्ति वर्णनं च क्रमेण सर्गे परिवर्धमाने कथापि दिव्या सनकादयस्ते भवद्विलोकाय विकुण्ठलोकं प्रपेदिरे मारुतमन्दिरेश मनोज्ञनैश्रेयसकाननाट्यैः अनेकवापी मणिमन्दिरैश्च अनोपमन्तं भवतो निकेतं मुनीश्वराः प्रापुरतीतकक्ष्याः भवत्तितृषून् भवनौ विविक्षून् त्वास्थौ जयत्तान् विजयोऽप्यरुन्धां तेषां च चित्ते पदमापकोपः सर्वं भवत्प्रेरणयैव भूमन् वैकुण्ठलोकान् चितप्रचेष्टौ कष्टौ युवान् दैत्यगतिं भजेतम् इति प्रशप्तौ भवताश्रयौ तौ हरिस्मृतिर्नोद्विधि नेमतुस्तान् तदेतदाज्ञाय भवानवाप्तः सहैव लक्ष्म्या बहिरम्बुजाक्ष खड्गेश्वरां सार्पितचारुबाहुः आनन्दयंस्तानभिराममूर्त्या प्रसाद्य गीर्भिस्तुवतो मुनीन्द्रान् अनन्यनाथावधपार्षदौ तौ संरम्भयोगेन भवैस्त्रिभिर्माम् उपेतमित्यातकृपण्यकादीः तदीयभृत्यावधकाश्यपातौ सुरारिवीरा उदितौ तुतौ तिथौ द्वौ सन्ध्या समुत्पादनकष्टचेष्टौ यमौ च लोकस्य यमाविवाण्यौ हिरण्यपूर्वः कशिपुः किलैकः परो हिरण्याक्ष इति प्रतीतः उभौ भवन्नाथमशेषलोकं रुषाण्यरुन्धान् निजवासनान्धौ तयो हिरण्याक्ष महासुरेन्द्रः रणाय धावन्ननवाप्तवैरी भवत्प्रियां शिमां सलिले निमज्य चचार गर्वात् विनतन् गदावान् ततो जलेशा सदृशं भवन्तं निशम्य बभ्राम गवेशयं स्वां भक्तैकदृश्यस्य कृपानिधे त्वं निरुन्धिरोकान् मरुतालयेश इति श्रीमन्नारायणीये सनकादीना वैकुण्ठप्रवेशवर्णनं जय विजयशापवर्णनं हिरण्यकशिपु हिरण्याक्षोत्पत्तिवर्णनं चेति एकादशं दशकं समाप्तं। नारायणाखिल गुरो भगवन् नमस्ते। नारायणाखिल गुरो भगवन् नमस्ते। द्वादशं दशकं वराहवतारवर्णनं भूम्युद्धरणवर्णनं च स्वायम्भुवो मनुरथो जनसर्गशीलः दृष्ट्वा महीमसमये सलिले निमग्नां शिष्टारमाप शरणं भवतङ्घ्रिसेवा तुष्टाशयं मुनिजनैः सकसत्यलोके कष्टं प्रजा सृजति मय्यव निर्निमग्ना स्थानं सरोज भव कल्पय तत्प्रजानाम् इत्येवमेष कथितो मनुना स्वयंभूः अम्भोरुहाक्ष तव पादयुगौ व्यचिन्तीत् हा हा विभो जलमगन्नियपिपं पुरस्तात् अत्याविमज्जति मही किमहं करोमि इत्थं त्वदङ्घ्रियुगलं शरणै यतोऽस्य नासापुडा समभव शिशुकोलरूपी अङ्गुष्ठमात्र वपुरुत्पतितः पुरस्तात्
भूयोध कुंभी सदृश समसृम्भत्थास्त्वम् अप्रे तथा विधमुदीक्ष्य भवन्तमुच्चैः विस्मेरात् विस्मेरता विधिरगात् सगसूनुभिस्वैः कोसावचिन्त्य महिमा किडिरुत्थितो मे नासापुटात् किमु भवेत् चितस्य माया इत्थो विचिन्तयति धादरी शैलमात्रः सत्यो भवन् किल जगज्जिद् घोरघोरम् तन्ते निनादमुपकर्ण्य जनस्तपस्थाः सत्यस्थिताश्च मुनयो नुनुवुर्भवन्तम् तत्स्तोत्र हर्षुलमनाः परिणत्य भूयः तोयाशयो विपुलमूर्तिरवादरस्त्वम् ऊर्ध्व प्रसारि परिधूम्रविधूतरोमा प्रोत्क्षिप्तवालधिरवाङ्मुखघोरघोणः दूर्णप्रतीर्ण जलतः परिघूर्णदक्ष्णा स्तोत्रोन्मुनीन् शिशिर यन्नवतेरिथत्वम् अन्तर्जलन्तनुसङ्कुलनक्रचक्रं भ्राम्यत्तिमिङ्गिलकुलं कलुषोर्मिमालम् आविश्य भीषणरवेण रसात्तलस्थान् आहम्बयन् वसुमतीमगवेश्यस्त्वम् दृष्ट्वा दैत्य हतकेन रसातलान्ते संवेशितां झटिति कोटकिडिर्विभो त्वम् आपातु कानविगणय्य सुरारिखेडान् तं श्राङ्कुरेण वसुधा मतथा सलीलम् अभ्युद्ध रन्नथ धरां दशनाग्रलग्न मुस्ताङ्कुराङ्कित इवाधिकपीरवात्मा उद्धूत घोर सलिलाञ्जलद्धेरुतञ्जन् किरीडावराग वपुरीश्वर पाहिरोगात् इति श्रीमन्नारायणीये वराहवतारवर्णनं भूम्युद्धरणवर्णनं चेति द्वादशं दशकं समाप्तं नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते अथ त्रयोदशं दशकं हिरण्याक्षवधवर्णनम् हिरण्याक्षं तावद्वरद भवदन्वेषणपरं चरन्तं सांवर्ते पयसि निजचङ्घा परिमिते भवद्भक्तो गत्वा कपटपरुधीर्नारदमुनिः शनैरुचे नन्दन् तनुजमपि निन्दं स्तव बलम् सा मायावी विष्णुहरति भवती या वसुमती प्रभो कष्टं कष्टं किमितमिति तेनाभिकथितः नदन् पासौ पासा वितिसमुनिना दर्शितपथः भवन्तं सम्प्रापद्धरनिधरमुद्यन्तमुदकात् अहो आरण्योऽयं मृग इति हसन्तं बहुतरैः दृक्तैर्विध्यन्तं तिथिसुतमवज्ञाय भगवन् महीं दृष्ट्वा दंष्ट्रा शिरसि चकितां स्वेन महसा पयोधावाधाय प्रसभमुदयुङ्क्तामृत विधौ गदापाणौ दैत्ये त्वमपि हि गृहीतोन्नतगदः नियुद्धेन क्रीडन् घटघटरवोद्घुष्टवियताम् रणालोकौत्सुक्यान् मिलति सुरसङ्घे धृतममुम् निरुन्ध्या सन्ध्यातः प्रथममिति धात्रा जगदिशे गतोन्मर्ते तस्मिन् तव खलु कदा यान्ति दिभुवः कदा घाता धूमौ झटिति पतितायामहकभो हो मृत्युस्मेरास्यस्त्वं तनुजकुलनिर्मूलनचनं महाचक्रं स्मृत्वा करभुवि तदा नो रुरुचिषे ततशूलङ्कालप्रतिमऋषि दैत्ये विसृजति त्वयि छिन्दत्येन करकलितचक्रप्रहरणात् समारुष्टो मुष्ट्या स खलु विदितं स्वां समतनोत्
गलन्माये मायास्त्वयि किल जगन्मोहनकरीः भवत्सक्रज्योतिष्कणलवनिपातेन विधुते ततो मायाचक्रे वितदघनरोषान्धमनसं गरिष्ठाभिर्मुष्टि प्रकृतिभिरभिघ्नन्तमसुरं स्वभाताङ्कुष्ठेन श्रवणपदमूले निरवधीः महाकाय सोऽयं तव चरणपादप्रमथितः गलत्रक्तो वक्त्रा गदोन्मर्ते तस्मिस्तव खलु गदा यान्ति भुवः कदा घाताद् भूमौ झटिति पतितायामहः भोः मृत्युस्मेरास्यस्त्वं तनुजकुलनिर्मूलनचनं महाचक्रं स्मृत्वा करभुवि दधानो रुरुचिषे तदशूलं प्रतिमरुषि दैत्ये विसृजति त्वयि छिन्दत्येन करकलितचक्रप्रहरणात् समारुष्टो मुष्ट्या स खलु विदुतं त्वां समतनोत् गलन्माये मायास्त्वयि खलु जगन्मोहनकरीः भवच्चक्रज्योतिष्कणलवनिपातेन विधुते ततो मायाचक्रे वितदघनरोषान्धमनसं गरिष्ठाद्भिर्मुष्टिप्रकृतिभिरभिघ्नन्तमसुरं स्वपाताङ्कुष्ठेन श्रवणपदमूले निरवधीः महाकाय सोऽयं तव चरणपादप्रमथितः गलत्रक्तो वक्त्रा तपततृषिभिः शिलाघितहतिः तथा त्वामुत्थामप्रमदभरविद्योतिहृदयाः मुनीन्द्रासान्त्राभिस्तुतिभिरणुवन्नध्वरतनुं क्वचिच्छन्दो रोमस्वपि घुषकनश्चक्षुषि कृतं चतुर्होतारोङ्घ्रौ श्रुकपि वदने चोदन इडा ग्रहाजिह्वायान्ते परपुरुषकरुणे च चमसाः विभो सोमो वीर्यौ वरद कलदेशेऽप्युपसतः मुनीन्द्रैरित्यादिस्तवनमुखरैर्मोदितमनाः महीयस्या मूर्त्या विमलतरकीर्त्या च विलसन् स्वधिष्ण्यं सम्प्राप्त सुखरसविहारी मधुरिपो निरुन्ध्यारोगं मे सकलमपि वातालयपते इति श्रीमन्नारायणीये हिरण्याक्षवधवर्णनं नाम त्रयोदशं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ चतुर्दशं दशकं कपिलोपाख्यानं समनुस्मृततावकाङ्घ्रियुग्मक समनुपङ्कजसम्भवाङ्गजन्मा निजमन्दरमन्दरायहीनं चरितं ते कथयन् सुकन्निनाय समये खलु तत्र कर्तमाख्यः द्रुहिणच्छाय भवस्तदीयवाचा धृतसर्गरसो निसर्गरम्यं भगवं स्वां मयुतं समासुषेवे शिषेवे गरुडोपरिकालमेघकम्रं विलसत्केलिसरोजपाणिपद्मं हसितोलसिताननविभुत्वं वपुराविष्कुरुषे स्म कर्तमाय स्तुवतो पुलकावृताय तस्मै मनुपुत्रीन्दयितानन्नवापि पुत्रीः कपिलं च सुतं स्वमेव पश्चात् स्वगतिं चाप्यनुगृह्य निर्गतो भूः समनुष्यतरूपया महिष्या गुणवत्या सुतया च देवहूत्या भवतीरितनारदोपदिष्टः समगात् ममागतिप्रतीक्ष्यम् मनुनोपकृतां च देवहूतिं
तरुणीरत्नमवाप्य कर्तमोऽसौ भवदर्चन निर्वृतोऽपि तस्यां शुश्रूषणया तदो प्रसादम् स पुनस्त्वत्पासन प्रभावा दयिता कामकृते कृते विमाने वनिता कुलसङ्कुलो नवात्मा व्यहरत्येव पदेषु देवहूत्यां शतवर्षमध्यतीत्य सोऽयं नवकन्या समवाप्य धन्यरूपाः वनयानसमुद्यतोऽपि कान्ता कुतकृत्वज्जननोत्सुकोऽन्यवात्सीत् निजभर्तृगिरा भवन्निषेवा निरताया मधदेव देवहूत्यां कपिलस्त्वमजा यथा जनानां प्रथयिष्यन् परमात्तत्त्वविद्यां वनमेयुषि कर्तमे प्रसन्ने मद सर्वस्वमुपादिशन् जनन्यै कपिलात्मकवायुमन्दिरेश त्वरितं त्वं परिपाहि मां कदौघात् इति श्रीमन्नारायणीये कपिलोपाख्यानं नाम चतुर्दशं दशकं समाप्तम्। श्री नारायणाखिल गुरो भगवन् नमस्ते, नारायणाखिल गुरो भगवन् नमस्ते। अथ पंचदशं दशकं कपिलोपदेशः। मतिरिकगुणसक्ता पन्थकृत्तेष्वसक्ता त्वमृत्कृत परुन्धे भक्तियोगस्तु सक्तिं मकदनकमलभ्या भक्तिरेवात्र साध्या कपिलतनुरिति त्वं देवहूत्यै निगादीः प्रकृतिमहदहङ्काराश्च मात्राश्च भूतानि अपि कृतपि दशाक्षी पौरुषः पञ्चविंशः इति विदित विभगो मुच्यते सौ प्रकृत्या कपिलतनुरिति त्वं देवहूत्यै निगादीः प्रकृतिगतगुणौघैर्नाच्यते पूरुषोऽयं यदि तु सजति तस्यां तद्गुणास्तं भजेरन् मदनुभजन तत्त्वालोचनैः साप्यपेयात् कपिलतनुरिति त्वं देवहूत्यै निगादीः विमलमतिरुपातैरासनात्यैर्मदङ्गं गर्डसमाधिरूढं दिव्यभूषायुधाङ्कं रुचितुलिततामलं शीलयेतालुवेलं कपिलतनुरिति त्वं देवहूत्यै निगादीः मम गुणगणलीलकरुणनैः कीर्तनाद्यैः मयि सुरसरितोघ प्रख्यचित्तानुवृत्तिः भवति परमभक्ति सा हि मृत्योर्विजेत्री कपिलतनुरिति त्वं देवहूत्यै निगादीः अहह बहुलहिंसा सञ्जितार्थैः कुटुम्बं प्रतिदिनमनुपुष्णन् त्रिजितो बाललाली विशतिः गृहसक्तो यादनामय्य भक्तः कपिलतनुरिति त्वं देवहूत्यै निगादीः युवति जठरखिन्नो जातबोधोऽप्यकण्ठे प्रसवगलितबोधपीडयो लङ्घ्य बाल्यम् पुनरपि पतमुह्यत्येव तारुण्यकाले कपिलतनुरिति त्वं देवहूत्यै निगादीः पितृसुरगणयाजी धार्मिको यो गृहस्थः स च निपतति काले दक्षिणाद्वोपगामी मयि निहित मकामं कर्म तु पदार्थं कपिलतनुरिति त्वं देवहूत्यै निगादीः इति सुविदितवेत्यान् देवहे देवहूतिं कृतनुतिमनुगृह्य त्वं गतो योगी संघैः विमलमतिरथासौ भक्तियोगेन मुक्तां त्वमपि जनहितार्थौ वर्तसे प्रागुदीच्यां परम किमु बहूत्या त्वत्पादाम्भोज
भक्तिं सकलभयविनेत्रीं सर्वकामोपनेत्रीं वतसि खलु दृढं त्वं तद्विधूयामयान्मे गुरुपवनपुरेश त्वय्युपाधस्त्वभक्तिम् इति श्रीमन्नारायणीये कपिलोपदेशन् नाम पञ्चदशं दशकं समाप्तं। नारायणाखिल गुरो भगवन्नमस्ते। नारायणाखिल गुरो भगवन्नमस्ते। अथ षोडशं दशकं नरनारायणावतारवर्णनं दक्षयागवर्णनं च। दक्षो विरिञ्चतनयोधमनोस्तनूजां लब्ध्वा प्रसूतिमिकषोडशचापकन्याः धर्मे त्रयोदश ततौ पितृषु स्वदाञ्च स्वाहां हविर्भुजि सतिं गिरिशे त्वदंशे मूर्तिर्हि धर्मगृहिणी शुशुवे भवन्तं नारायणं नरसघं महितानुभावम् यज्जन्मनि प्रमुदिताः कृततोर्यघोषाः पुष्पोत्करान् प्रववृषो नुनुवुः सुरौघाः दैत्यं सहस्रकवचं कवचैः परीतं साहस्रवत्सरतपःसमराभिलव्यैः पर्याय निर्मिततपःसमरौ भवन्तौ शिष्टैककङ्कटममुन्नियहतां सलीलम् अन्वाचरन्नुपतिशन्नपि मोक्षधर्मं त्वं भ्रातृमान् पतरिकाश्रममध्यवात्सीः शक्रोधते शमतपोफलनिस्सहात्मा दिव्याङ्गना परिवृतं प्रजिघायमानम् कामो वसन्तमलयानिलबन्धुशाली कान्ताकटाक्षविशिखैर्विकसद्विलासैः विध्यन्मुहुर्मुहुरकम्पमुदीक्ष्य च त्वां भीतस्त्वया जगते मृदुहासभाजा भीत्या लमङ्गजवसन्तसुराङ्गनावः मन्मानसन्द्विहजुषुद्धमिति ब्रुवाणः तौ विस्मयेन परितस्तु पतामथैषां प्रादर्शयस्व परिचारककातराक्षीः सम्मोहनाय मिलिता मदनादयस्ते तद्दासिका परिमलैः किलमोकमापुः तत्तान् त्वया च जगृहुस्त्रपयैव सर्वासि गर्व शमनीं पुनरुर्वशीं ताम् दृष्ट्वोर्वशीं तव कथाञ्च निशम्य शक्रः पर्याकुलो जनि भवन्महिमाममर्षात् एवं प्रशान्तरमणीयतरावतारा त्वत्तोऽधिको वरद कृष्णतनुस्त्वमेव तक्षस्तु धातुरतिलालनया रजोऽन्धः नात्यादृतस्त्वयि च कष्टमशान्तिरासीत् येन व्यरुन्ध स भवत्तनुमेव शर्वं यज्ञे च वैरपिशुने स्वसुताप्यमानीत् क्रुद्धेशमर्तितमघः सतु कृत्तशीर्षः देवप्रसादित हरात्तलब्धजीवः त्वत्पूरितक्रतुवरः पुनरापशान्तिं सत्वं प्रशान्तिकर पाहि मरुत्पुरेश इति श्रीमन्नारायणीये नरनारायणावतारवर्णनं दक्षयागवर्णनं चेति षोडशं दशकं समाप्तम्। नारायणाखिल गुरो भगवन्नमस्ते। नारायणाखिल गुरो भगवन्नमस्ते। अथ सप्तदशं दशकं ध्रुवचरितवर्णनम् उत्तानपातनिरुपतेर्मनुनन्दनस्य जाया बभूव सुरुचेर्नितरामभीष्टा अन्या सुनीतिरिति भर्तुरनादृता सा त्वामेव नित्यमगदी शरणं गताभूत् अङ्गे पुत्रकमुत्तमन्तं दृष्ट्वा ध्रुवः किल सुनीतिसुतोधिरोक्ष्यन् आचिक्षिपे किल शिशुः सुतरां सुरुच्या दुःसन्त्यजा खलु भवद्विमुखैरसूया
तन्मोहिते पितरि पश्यति धारवश्ये दूरं दृक्ति निगतः स गतो निजाम्बां सा विश्वकर्म गतिसन्तरणाय पुंसां तत्पादमेव शरणं शिशवे शशंसम् आकर्ण्यसोऽपि भवदर्चन निश्चितात्मा मानी निरेत्य नगरात् किल पञ्चवर्षः सन्दृष्ण निवेदित मन्त्रमार्गः त्वामारराध तपसा मधुकाननान्ते तादे विषण्ण हृदये नगरीं गतेन श्रीनारदेन परिसान्कृतचित्तवृत्तौ बालस्त्वदर्पितमनः क्रमवर्धितेन निन्ये कठोर तपसा किल पञ्चमासान् तावत्तपोफलनिरुच्छ्वसिते तिगन्ते देवार्थितस्त्वमुदयत् करुणाद्रचेताः त्वत्रूपचित्रसनिलीनमदेः पुरस्तात् आविर्बभूविध विभो गरुडाधिरूढः त्वद्दर्शनप्रमदभारतरङ्गितन्तं दृग्भ्यान्निमग्नमिव रूपरसायनीते तुष्टूषमाणमवगम्य कपोलदेशे सम्पृष्टवानसि धरेण तथा धरेण तावत् विबोध विमलं प्रणुवन्तमेनम् आभाषथास्त्वमवगम्य तदीयभावम् राज्यं चिरं समनुभूय भजस्व भूयः सर्वोत्तरं ध्रुवपदौ विनिवृत्तिहीनम् इत्युचिषि त्वयि गदे नृपनन्दनोऽसौ आनन्दिताखिलजनो नगरीमुपेतः ते मे चिरं भवदनुग्रहपूर्णकामः तते कते च वनमातृतराज्यभारः यक्षेण देव निगते पुनरुत्तमेऽस्मिन् यक्षैः स युद्धनिरतो विरतो मनोक्त्याम् शान्त्या प्रसन्न हृदया धनदातुपेता त्वद्भक्तिमेव सुदृढामवृणोन्महात्मा अन्ते भवत्पुरुषनेतविमानयातः मात्रा समं ध्रुवपदे मुदितोऽयमास्ते एवं स्वभृत्य जनपालनलोलधीस्त्वं वातालयाधिपनिरुन्धि ममामयौघान् इति श्रीमन्नारायणीये ध्रुवचरितवर्णनं नाम सप्तदशं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ अष्टादशं दशकं पृथुचरितवर्णनं चादस्य ध्रुवकुल एव दुङ्गकीर्तेः अङ्गस्य व्यजनिसुतस्सवेन नामा यत्योषव्यधितमतिः स राजवर्यः त्वत्पादे निकितमनावनङ्गतोऽभूत् पापोपेक्षिततलपालनाय पौराद्यैरुपनिकितः कठोरवीर्यः सर्वेभ्यो निजफलमेव प्रशंसन् भूचक्रे तव यजनान्ययन्यरौत्सीत् सम्प्राप्ते हितकथनाय तापसौघे मत्तोऽन्यो भुवनपतिर्न कश्चनेति त्वन्निन्दावचनपरो मुनीश्वरैस्तैः शापाग्नौ शलभत शामनायिवेनः तन्नाशात् खलजनभीरुकैर्मुनीन्द्रैः तन्मात्रा चिरपरिरक्षिते तदङ्गे त्यक्ताघे परिमथिता तथोर्दण्डात् दोर्दण्डे परिमथिते त्वमाविरासीः विख्यातपृथुरिति तापसोपदिष्टैः सूतात्यैः परिणुत भाविभूरिवीर्यः वेनात्या कपलित सम्पदन् धरित्रीम् आक्रान्तान् निजधनुषा समामकार्षीः भूयस्तान् निजकुलमुख्यवत्सयुक्तैः देवात्यैः समुचितचारुभाजनेषु अन्नादीन्यभिलषितानि यानि तानि
स्वच्छन्दं सुरभितनो मधुतहस्त्वम् आत्मानै यजति मघैस्त्वयि त्रिधामन् आरब्धे शततमवाजिमेधयागे स्पर्धालुशतमख एत्य नीचवेषः कृत्वाश्वन् तव तनयात् पराजितोऽभूत् देवेन्द्रं मुहुरिति वाजिनं हरन्तं वह्नौ तं मुनिवरमण्डले जुहूषौ रुद्धाने कपलभवे कृतो समाप्तौ साक्षात् त्वं मधुरिपुमैक्षथा स्वयं स्वं तौ वरमुपलभ्य भक्तिवेकां गङ्गान्ते विहितपथः कदापि देव सत्रस्थं मुनिनिवहं हितानि शंसन् यैशिष्ठासनकमुखान् मुनीन् पुरस्तात् विज्ञानं सनकमुखोदितं ददानः स्वात्मानं स्वयमगमो वनान्तसेवी तत्रादृभृत्तु वपुरीश चत्वरं मे रोगौघं प्रशमय वादगेहवासिन् इति श्रीमन्नारायणीये पृथुचरितवर्णनं नाम 18 दशकं समाप्तं। नारायणाखिल गुरो भगवन्नमस्ते, नारायणाखिल गुरो भगवन्नमस्ते। अथ 19विंशतितमं दशकं प्राचेतसकथानुवर्णनं। पृथोस्तु नक्ता पृथुधर्मकर्मढः प्राचीनवर्गेर्युवतौ शतत्रुतौ प्रचेतसो नाम सुचेतसस्सुतान् अजीजनत्वत्करुणाकुरानिव पितुशुश्रूषा निरतस्य शासनात् भवत्तपस्याभिरता दशापि ते पयोनिधिं पश्चिममेत्य तत्तरे सरोवरं सन्तदृशोर्मनोहरम् तथा भवत्तीर्थमिदं समागतः भवो भवत्सेवकदर्शनादृतः प्रकाशमासाद्य पुरः प्रचेतसाम् उपादिशत् भक्ततमस्तवस्तवम् स्तवञ्जवन्तस्तममे जलान्तरे भवन्तमासे विशतायुधं समाह भवत्सुखास्वादरसादमीक्ष्वियान् बभूव कालो ध्रुववर्णशीघ्रताम् तपोभिरेषामतिमात्रवर्तिभिः सयज्ञहिंसा निरतोऽपि पावितः पितापि तेषां गृहयातनारदप्रदर्शितात्मा भवतात्मताययौ कृपाफलेनैव पुरप्रचेतसां प्रकाशमागाः पदकेन्द्रवाहनः विराजिचक्रादिवरायुधांशुभिः भुजाभिरष्टाभिरुदञ्जितस्तुतिः प्रचेतसां तावदया च तामपि त्वमेव कारुण्यभराद्वरानदाः भवद्विचिन्तापि शिवाय देहिनां भवत्वसौ रुद्रनुतिश्च कामदाम् अवाप्य कान्तान् तनया महीरुहां तया रमुध्वन् दशलक्षवत्सरीं सुतोऽस्तु दक्षो ननु तक्षणा च मां प्रयास्यथेदिन्यगदो मुदैवतान् ततश्च ते भूतलरोधिनस्तरून् कृथा दहन्तो गृहिणेन वारिताः द्रुमैश्च तत्तान् तनयामवाप्यतां तदुक्तकालं सुखिनोभिरेमिरे अवाप्य दक्षञ्च सुदं कृताध्वराः प्रचेतसो नारदलब्धया धियाम् अवापुरानन्दपदं तथाविधः त्वमीश वातालयनाथ पाहि माम् इति श्रीमन्नारायणीये प्रचेतसकथानुवर्णनं नाम
एकोनविंशतितमं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। विंशतितमं दशकं ऋषभयोगीश्वरचरितवर्णनं। प्रियव्रतस्य प्रियपुत्रभूतात् आग्नेयधराजा तुतितो हि नाभिः। त्वां दृष्टवानिष्टतमिष्टिमध्ये तवैव तुष्ट्यै कृतयज्ञकर्म। अभिष्टुतस्तत्र मुनीश्वरैस्त्वं राज्ञस्त्वतुल्यं सुतमर्थ्यमाणः। स्वयं जनिष्येऽहमिति ब्रुवाणः तिरोदधा बर्हिषि विश्वमूर्ते। नाभिप्रियाया मधमेरुदेव्यां त्वमंशतो भूर्षभाभितानः। अलोकसामान्यगुणप्रभाविता शेषजनप्रमोदः। त्वयि त्रिलोकी भृतिराज्यभारं निधाय नाभिः सह मेरुदेव्या। तपोवनं प्राप्य भवन्निषेवी गतः किलानन्दपतन् पतन्ते। इन्द्रस्त्वदुत्कर्षकृतातमर्षात् ववर्षनास्मिन् न जनाभवर्षे। यदा तदा त्वन्निजयोगशक्त्या स्ववर्षमेन त्वयदा व्यतद्धासु वर्षम्। जितेन्द्रतत्तां कमनीं जयन्तीम् अधोत्वहन्नात्मरताशयोऽपि। अजीजनस्तत्र शतन्तनूजान् येषां स्थितीशो भवतोऽग्रजन्मा। न वा भवन् योगिवरा नवान्ये त्वपालयन् भारतवर्षखण्डान्। सैका त्वशीतिस्तव शेषपुत्राः तपोबलात् भूसुरभूयमीयुः। उक्त्वा सुतेभ्योऽध मुनीन्द्रमध्ये विरक्तिभक्त्यन्वितमुक्तिमार्गम्। स्वयं गतः पारमहंस्य वृत्तिम् अधा जडोन्मत्तपिशाचचर्याम्। परात्मभूतोऽपि परोपदेशं कुर्वन् भवान् सर्वनिरस्यमानः। विकारहीनो विचचार कृत्स्नां महीमहीनात्मरसाभिलीनः। क्षयोव्रतङ्गो मृगकाकचर्यां सिरञ्चरन्नाप्यपरं स्वरूपं। तवाकृताङ्कः कुडकाचले त्वं तपान् ममापाकुर्वातनाथ। इति श्रीमन्नारायणीये ऋषभयोगीश्वरचरितवर्णनं नाम विंशतितमं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ एकविंशतितमं दशकं जम्बूद्वीपादिषु भगवदुपासना प्रकारवर्णनम्। मध्योद्भवे भुवयिलावृतनाम्नि वर्षे गौरी प्रधानवनिता जनमात्रभाजी। शर्वेण मन्त्रनुदिभिः समुपास्यमानं सङ्कर्षणात्मकमधीश्वर संशये त्वाम्। भद्राश्वनामकैलावृतपूर्ववर्षे भद्रश्रवोभिर्ऋषिभिः परिणूयमानम्। कल्पान्तगूढनिगमोद्धरणप्रवीणं ध्यायामि देव हयशीर्षतनुं भवन्तम्। ध्यायामि दक्षिणगते हरिवर्षवर्षे प्रह्लादमुख्यपुरुषैः परिसेव्यमानम्। उत्तुङ्गशान्तधवलाकृतिमेकशुद्धज्ञानप्रदन् नरहरिं भगवन् भवन्तम्। वर्षे प्रतीचि ललितात्मनि केतुमाले लीलाविशेषललितस्मितशोभनाङ्गम्। लक्ष्म्या प्रजापतिसुतैश्च निषेव्यमानं तस्याः पर्याय धृतकामतनुं भजे त्वाम्। रम्ये कृतीचि खलु रम्यकनाम्नि वर्षे तत्वर्षनाथमनुवर्य सपर्यमानम्। भक्तैकवत्सलमत्सरकृत्सुभान्तं मत्स्याकृतिं भुवननाथ भजे भवन्तम्। वर्षं प्रण्यमय समाह्वयमौतराहं
आसीनमत्रिधृतिकर्मढकामठाङ्गम् संसेवते पितृगणप्रवरोर्यमायम् तन्त्वां भजामि भगवन् परचिन्मयात्मन् किञ्चोत्तरेषु पुरुषि प्रियया धरण्या संसेवितो मकितमन्त्रनुतिप्रभेदैः तंष्ट्राग्रगृष्टघनपृष्ठगरिष्ठवर्ष्मा त्वं पाहि विघ्ननुदयज्ञवराहमूर्ते यां दिशं भजति किं भुजा पुरुषाख्यवर्षे संसेवितो हनुमता दृढभक्तिभाजां सीताभिराम परमाद्भुतरूपशाली रामात्मक परिलसन् परिपाहि विष्णो श्रीनारदेन सह भारतखण्डमुख्यैः त्वं साङ्ख्ययोगनुद्भिः समुपास्यमानः आकल्पकालमिक साधुजनाभिरक्षी नारायणो नरसखः परिपाहि भूमन् प्लाक्षेरुकरूपमयि शाल्मलइन्दुरूपं द्विबे भजन्ति कुशनामनिवह्निरूपं क्रौञ्चेम्बुरूपमध वायुमयं च शाके त्वां ब्रह्मरूपमपि पुष्करनाम्नि लोकाः सर्वैर्ध्रुवादिभृडुप्रकरैर्ग्रहश्च पुच्छादिकेष्व वयवेशविकल्प्यमानैः त्वं शिंशुमारवपुषा महतामुपास्य सन्ध्यासुरुन्धि नरकं मम सिन्धुशायिन् पातालमूलभुवि शेषतनुं भवन्तं लोलैककुण्डलविराजिसहस्रशीर्षं नीलाम्बरं धृतहलं भुजगाङ्गनाभिः जिष्टं भजे हरकथान् कुरु गेहनाथम् इति श्रीमन्नारायणीये चम्पूद्विपादेषु भगवत्पासना प्रकारवर्णनं नाम विंशतितमं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते, नारायणाखिलगुरो भगवन्नमस्ते। अथ द्वाविंशतितमं दशकम् अजामिलोपाख्यानम्। अजामिलो नाम महीसुरः पुरा चरन् विभो धर्मपदान् गृहाश्रमे गुरोर्गिराकाननमेत्य दृष्टवान् सदृष्टशीलां कुलटामदाकुलां स्वतः प्रशान्तोऽपि तथा कृताशयः स्वधर्ममुत्सृज्य तया समारमन् धर्मकारी दशमी भवन् पुनः तथो भवन्नाम युते सुते रतिं समृत्युकाले यमराज किङ्करान् भयङ्करां स्त्रीनभिलक्षयन् भियां पुरा मनात् तत्स्मृतिवासनाबलात् जुगाव नारायण नामकं सुतम् दुराशयस्यापि तथा त्वनिर्गतत्वदी नामाक्षरमात्रवैभवात् पुरोभिपेतो भवदीयपाशदाः चतुर्भुजाः पीतपटा मनोरमाः अमुञ्च सम्पाश्य विकर्षतो भरान् विमुञ्चतेत्यारुरुधुरुपलादमे निवारितास्ते च भवज्जनैस्तदा तदीयपापन् निखिलन्यवेदयन् भवन्तु पापानि कथन्तु निष्कृते कृतेऽपि भूतण्ड नमस्ति पण्डिताः न निष्कृतिः किं विदिता भवादृशाम् इति प्रभो त्वत्पुरुषापभाषिरे श्रुतिस्मृतिभ्या विहिता प्रतादयः पुनन्ति पापन्ननुनन्ति वासनाम् अनन्तसेवात् निकृन्तति त्वयि इति प्रभो त्वत्पुरुषापभाषिरे अनेन भोजन्म सहस्रकोटिभिः कृतेषु पापेष्वपि निष्कृतिः कृताम् यदगृहीणाम भयाकुलो हरेः इति प्रभो तत्पुरुषापभाषिरे नृणाम बुद्ध्यापि मुकुन्द कीर्तनं तहत्य गौघान् महिमास्य तादृशः यथाग्नि तेधांसि यथौषधङ्गतान् इति प्रभो तत्पुरुषापभाषिरे इतिरिदैर्यां यपठैरपाश्रुते भवत्पठानां च गणे तुरोहिते
भवत्स्मृतिं कञ्चन कालमाचरन् भवत्पदं प्रापि भवत्पठैरसौ स्वकिङ्करावेदन शङ्कितो यमः तद्दङ्घिरिभक्तेष्ण गम्यतामिति स्वकीयभृत्या न शिक्षतुक्षकैः सतेव वातालयनाथ पाहि माम् इति श्रीमन्नारायणीये अजामिलोपाख्यानं नाम द्वाविंशतितमं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ त्रयोविंशतितमं दशकं दक्षचरितं चित्रकेतुपाख्यानं च प्राचेतसस्तु भगवन्नपरो हि दक्षः तत्सेवनं विदित्थसर्गविवृद्धिकामः आविर्बभो विधतता लसतक्षबाहुः तस्मै वरं ददिद्धताञ्च वधूमसिग्नीम् तस्यात्मजास्तव युधमीश पुनः सहस्रं श्रीनारदस्य वचसा तव मार्गमाबुः नैकत्रवासमृषये समुमोच शापं भक्तोत्तमस्त्ववृषीर्ननुग्रहमेव मेने षष्ट्या ततो दुहितृभिस्सृजतः कुलौघान् दौहित्रसू सूनुरथ तस्य च विश्वरूपः त्वत्स्तोत्रवर्मिदमजा भयदिन्द्रमाजौ देवतृतीयमहिमा खलु सर्वजैत्रः प्राक्षूरसेन विषये किल चित्रकेतुः पुत्राग्रही निरुपतिरङ्गिरसप्रभावात् लब्ध्वैक पुत्रमध तत्र हदे सपत्नी सङ्घैरमुह्य तव शस्तव माययासौ तन्नारदस्तु सममङ्गिरसा दयालुः सम्प्राप्य तावदुपदर्श्य सुतस्य जीवम् कस्यास्मि पुत्र इति तस्य गिरा विमोहं त्यक्त्वा त्वदर्शनविधो निरुपतिन्ययुङ्क्त स्तोत्रं च मन्त्रमपि नारदतोऽथ लब्ध्वा तोषाय शेषवपुषो ननु ते तपस्यन् विद्याधराधिपतितां सति सप्तरात्रे लब्ध्वाप्यकुण्ठमतिरन्वभजत् भवन्तम् तस्मै मृणालधवलेन सकष्टशेष्णा रूपेण बद्धनुति सिद्ध गणावृतेन प्रादुर्भवन्नचिरतो नुदिभिः प्रसन्नः तत्त्वात्मतत्त्वमनुगृह्य तिरोदधाथ तद्भक्तमौलिरधसोऽपि च लक्षलक्षं वर्षाणि हर्षुलमना भुवनेषु कामम् सङ्कापयन् गुणगणन् तव सुन्दरिभिः सङ्कातिरेकरहितो ललितं चचार अत्यन्तसङ्गविलयाय भवत्प्रणुन्नः नूनं सरूप्य गिरिमाप्य महत्समाजे निःशङ्कमङ्गकृतवल्लभमङ्गजारिं तं शङ्करं परिहसन् नुमयाभिषेपे निःसम्भ्रमस्त्वयमया चितशापमोक्षः पृथ्रासुरत्वमुपगम्य सुरेन्द्रयोधी भक्त्यात्मतत्त्वकथनैः समरे विचित्रं शत्रोरपि ब्रह्ममपास्य कथः पतन्ते त्वत्सेवतेन तिथिरिन्द्रवधूत्यथापि तान् प्रत्युतेन्द्र सुकृतो मरुतोऽभिलेभे तुष्टाशयेऽपि शुभदैव भवन्निषेवा तत्तादृशस्त्वमव मां पवनालयेश इति श्रीमन्नारायणीये दक्षचरित्रं चित्रकेतुपाख्यानं चेति त्रयोविंशतितं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते।